स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना पोषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम प्रातरुचितं भगमुग्रगुं हुवेम वयं पुत्रमदिते यो विधर्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षेत्याह भगप्रणेतर्भग सत्यराधो भगेमान् धियमुद वददन्नः भगप्रणो जनयगोभिरश्वै भगप्रणभृण्रुवन्तस्याम उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्ना उतोदितामघवन् सूर्यस्य वयं देवानागं सुमतोऽस्याम भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भग सर्व इज्जो हवेमि स न भगपुर एता भवेह समध्वरा योषसो नमन्ददधिक्रावे वशुचये पदाया वाचेनं भगन्नारथमिवाश्वावाजिन आवहन्तो अश्वावतीर्गोमतीर्न उषासो वीरवती सदमुच्छन्तु भद्राः हृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः योमाग्ने भागिनगुं सन्तमथा भागं च कीर्षति भागमग्ने तङ्कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः दधिक्रावण्णो अकारिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगं शितारिषत् आपोहिष्ठामयो भुवस्थान ऊर्जे दधातना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्घमामवो यस्य क्षयाय जिन्मथा आपो जनयता च नः हिरण्यवर्णाशुजयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भं दध्रे विरूपास्तान आपश्यज्ञस्यो न भवन्तो यासागं राजा वर्णो याति मध्ये सत्यान् ऋते अवपश्यन् जनानाम् मधुश्चतश्चुतयो याः पावकास्तान आपश्यज्ञस्यो न भवन्तो यासान् देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यज्ञस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्यवया तनुवो प्रस्पृशत त्वचं मे सर्वागम् अग्नेगुं रप्सुषतो हुवे गोमयि वर्जो बलमोजो निधत्ता पवमानः सुभर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्दर ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्याघात् यस्यै बह्वीस्तनवो वीतपृष्ठाः तया मदन्तः सदमाद्येषो वयग्रस्यामपतयोरयेण वैश्वानरो रश्मिभिर्मा पुनातो
वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रुभिः वर्षिष्ट्यैर्देवमन्मभिः अग्ने रक्षैः पुनाहिमा एन देवा अपुनता एनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतकम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पेर्नोदकम् पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः पावमानीर्दिशन्तु नः इमम् लोकमतो अमुम् कामान् समर्दयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि कृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वनृतकम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यम् पवित्रम् शतोद्यामकम् हिरण्मयम् तेन ब्रह्म